ஸ்ரீ சுத்தம் ஒரு விளக்கம் பார்க்கடலில் இருந்து தோன்றிய மகாலட்சுமி தரித்திரத்தை போக்கி தனத்தை அளிக்கும் சக்தி பெற்றவள் இல்லாமை என்ற சொல்லை இல்லாமல் செய்பவள் ஒருவருக்கு பொன் பொருள் ஆடை ஆபரணங்களை தருவதும் மகாலட்சுமியே ஸ்ரீசுக்தத்தை தினமும் பாராயணம் செய்தால் வாழ்க்கை வளம் பெருகும் மந்திர பாராயணம் செய்ய முடியாதவர்கள் தோறும் இந்த மந்திரத்தை செவி வழி கேட்டாலே திருமகளின் திருவருளை பெற முடியும் வாழ்வில் எல்லா வளமும் பெற செல்வ திருமகளை பிரார்த்திப்போமாக ஹிரண்யபர்ணாம் ஹரிணீம் ஸ்வர்ண ரஜஸ்தரஜாம் चन्द्रां किरण्मयीं लक्ष्मीं आवह ताम् आवह जातवेतो लक्ष्मी मनपकामिनीं यस्यां हिरण्यं भिन्देयं कामस्वं पुरुषानहम् अस्पपूर्वां रदमध्या हस्तिनाथप्रबोधिनीं श्रियं देवीमुभवये श्रीमादेवीर्जुषतां कां सोस्मितां हिरण्यप्राकार मार्द्रां ज्वलन्तीं धृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां दामिको बहुये श्रियं चंद्रां प्रभासां यशसा ज्वलंतीं श्रियं लोके देवजुष्टा मुथारं तां पद्मिनीमीं चरणमखं प्रभद्ये अलक्ष्मीर्मे नश्यत्यां ध्वाम्बृणे आदित्यवर्णे तपसो दिजाथो वनस्पतिस्तव वृक्षद बिल्वः तस्य फलानि मायान्त राया सबाल उपर्तिस्मिना सखा प्रथुर्भूतस्राष्ट्री स्त्तिम दधाधुमे शुडिभा ज्येष्ठ मलक्ष्मीं नासयां यघम् अबूदिमसृप्तिं स सर्वां निर्नुत मे गृहात् खतद्वारां दुरादर्शाम् नित्यपोष्टां करिषिणीं ईश्वरीं कुं सर्वभूतानाम् तामि कोपवज्ञे श्रीयम् मनसहा काममकोनि वासस्तय मसिमहि वसुनाम रूपमानस्य मयि श्री श्रयताम यशहा कर्दमेने प्रजाभूतमयि संभव गर्तम श्रियं वासयमे कुले मातरं पद्ममालिनी सिक्लीत वसमे गृहे निसदेविं मातरं श्रियं वासयमे कुले आर्द्रां जहरिणीं यष्टि भिन्न कलाम पद्म मालिनीम चंद्राम किरण मायिम लक्ष्मीम जात भेदोम आवहा अर्थ्राम पुष्करनीम पुष्टिम स्वर्णम केम सूर्याम किरण लक्ष्मीम आवह तां म आवह जातवेतो लक्ष्मीमनकामि यस्यां हिरण्यं प्रपूतं कावो दास्योस्वानुविन्तेयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोकुले द्वत्पादपद्मं मयि सन्निधस्तव श्रियै जाद श्रिय आनिर्याय श्रियं वयो जनितृभ्यो दथात श्रियं वसान अमृतवमायन् भवन्ति सत्यः समिता मितत्य सन्ततमृषा विषक्रुद्यं सन्तत्तं सन्तीयते प्रजया वसुभिः य एवं वेत् ॐ महादिव्येष विद्महे विष्णुपद्ीश धीमहि तन्नो लक्ष्मी प्रचोदया श्रीसूक्तं श्लोकं सम्पूर्णम्